स्वस्ति सर्वं जगदिदं तत्तो जागते स्वाहा सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं दैलयमेष्यति त्वम्भो बलापोनलोनलोनभस्वा त्रयादीतः त्वं देहत्रयादीतः त्वं कालत्रयादीतः त्वं मूलाधारे स्थितोऽसि नित्यं स्वाहा शक्तित्रयात्मकः योगिनो ध्यायन्ति नित्यं तं ब्रह्मात्मं विष्णुस्तो रुद्रस्तमिन्द्रस्तमग्निस्तो वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्सु परो स्वाहा अनादिं पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः प्रतरः अर्धेन्दुलसितं दारेण ऋद्धम् एतत्तमनस्वरूपं गकारः पूर्वरूपं मकारो मध्यमरूपम् अनुस्वारशान्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेश विद्यागणकर्षिः न सत्यागत्री छन्दः श्रीमहागणपतिर्देवता स्वाहा ॐ गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तः प्रचोदयात् स्वाहा स्तम्भाजमङ्कुशधारणं भजन्त्यवराध्यायन्त नित्यं स्वत्वं ब्रह्मात्मं विष्णुस्वं रुद्रस्वं इन्द्रस्वं अग्निस्वं वायुस्वं सूर्यस्वं चन्द्रमास्वं ब्रह्मभूर्भुवस्वरं स्वाहा नादेन पूर्वमुच्चार्य भग्नादेन तदनन्तरम् अनुस्वारः परतरः अर्थेन्दुलसितं दारेण ऋद्धम् स्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्धिः सैषा गणेश विद्यागणकर्षिः न गायत्री छन्दः श्रीमहागणपतिर्देवता स्वाहा ॐ गणपतये नमः स्वाहा एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तः प्रचोदयात् स्वाहा एकदन्तं चित्रहस्तं पाशमङ्कुशधारणं रदन्तव्रतं हस्तैर्बिभ्राणं भूषगध्वजं रक्तल्लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तगन्धानरुक्ताङ्गरक्तपुष्पैः सुपूजितं भक्तानुकं नमस्कृतम् आविर्भवतं दृष्ट्यादो ब्रूयात् परं एवं ध्यायति यो नित्यं स योगी योगिनां स्वाहा नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवर्धमूर्तये नमो नमः स्वाहा ॐ नमस्ते गणपतये त्वमेव केवलं भक्तासि त्वमेव केवलं भक्तासि त्वमेव सर्वं खलुदं ब्रह्मासि स्वाहा त्वमेव गरन्दं ब्रह्मासि त्वं साक्षात् अवश्रोतारम् अवधातारम् अवधातारम् अवानोजानवशिष्यं स्वाहा अवभरस्तात् अवतरस्तात् अवदति त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमया विज्ञानमयोऽसि सर्वं जगदन्त्वत्तो जायते सर्वं जगदन्त्वत्तस्तिष्ठति सर्वं जगदेन्द्वयेवेष्यते सर्वं जगदेन्द्वयप्रत्ययते त्वं भूमिरापो योगिनाध्यायन्ति नित्यं त्वं ब्रह्मात्मं विष्णुस्वं रुद्रस्वं इन्द्रस्वं अग्निस्वं वायुस्वं सूर्यस्वं चन्द्रमास्वं ब्रह्मभूर्भुवस्वरं स्वाहा गणादें पूर्वमुच्चार्य वर्णार्थेन्दुलसितौ तारेण रुद्धम् एतत्तमनस्वरूपं गकारः पूर्वरूपं बिन्दुरुत्तररूपं एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तः प्रचोदयात् स्वाहा एकदन्तं चतुर्हस्तं पाशमङ्कुशधारणं रदन्तव्रतं हस्तैर्बिभ्राणं भूषगध्वजं गन्धाल्लब्धां गणपत्यपुष्पैः सुपूजितं भक्तानुकम्पनं जगत्कारणमस्कृतम् आविर्भवतं च दृष्ट्यादो प्रकृते नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः स्वाहा ॐ शान्तिः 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 ॐ स्वाहा ॐ श्रीं स्वाहा ॐ श्रीं ह्रीं स्वाहा ॐ श्रीं ह्रीं क्लीं स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे स्वाहा ॐ श्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा सर्वजनं मे वशमानय इदन्न मम स्वस्वाहा सूर्यायेदन्न मम भूर्भुवस्वस्वाहा చెప్పుకోండమ్మా స్వస్తి శ్రద్ధాం మేధాం యశః ప్రజ్ఞాం విద్యాం బుద్ధిం శ్రియం బలం ఆయుష్యం తేజః ఆరోగ్యం దేహి మే హవ్యవాహన శ్రియం దేహి మే
హవ్యవాహన ఓం నమ ఇతి అందరూ కూడా దోసరి పట్టి మనస్సులో జయ చండీ భక్తవత్సరే పరాత్పరే పరమ పావనే హర రమేశ్వర ప్రీత్యర్థం సకలదోషనిర్హరణార్థం రుద్రహవనం కరిష్యే నమః अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिः स्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता अग्निक्रतुशरमाजामिष्टगाजाकुं रुद्रहवने विनियोगः మీ గోదావరి ఛానల్ను సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.